अथ अष्टाविंशः सर्गः। प्रावृढजृम्भणम्। स तथा वालिनं हत्वा सुग्रीवमभिषिच्य च वसन् माल्यवतः पृष्ठे रामो लक्ष्मणमब्रवीत्। स तथा वालिनं हत्वा सुग्रीवमभिषिच्य च वसन् माल्यवतः पृष्ठे रामो लक्ष्मणमब्रवीत्। अयं स कालः सम्प्राप्तः समयोऽद्याजलागमः सम्पश्य त्वं नभो मेघैः संवृतं गिरिसन्निभैः। नवमासधृतं गर्भं भास्करस्य गभस्तिभिः पीत्वा रसं समुद्राणां द्यौः प्रसूते रसायनम्। शक्यमम्बरमारोक्य मेघसोपानपङ्क्तिभिः कुटजार्जुनमालाभे अलङ्कर्तं दिवाकरम्। सन्ध्यारागोत्थितैस्ताम्रैः अन्तेष्वधिकपाण्डरैः स्निग्धरभ्रपटच्छेदैः बद्धव्रणमिवाम्बरम्। मन्दमारुतनिःश्वासं सन्ध्याचन्दनरञ्जितम् आपाण्डुजलदं भाति कामातुरमिवाम्बरम्। एषा घर्मपरिक्लिष्टा नवबारिपरिप्लुता सीतेव शोकसन्तप्ता मही बाष्पं विमुञ्चति। मेघोदरविनिर्मुक्ताः कक्लारसुखशीतलाः शक्यमञ्जलिभिः पातुं वाताः केतकगन्धिनः। एष पुल्लार्जुनः शैलः कैतकैरधिवासितः सुग्रीव इव शान्तारेर्धाराभिरभिषच्यते। मेघकृष्णाजिनधरा धारयज्ञोपवीतिनः मारुता पूरितगुहाः प्राधीता इव पर्वताः। कशाभिरिह हैमीभिः विद्युद्भिरभिताडितम् अन्तस्तनितनिर्घोषं सवेदनमिवाम्बरम्। नीलमेघाश्रिता विद्युत् स्फुरन्ते प्रतिभाति मे स्फुरन्ते रावणस्याङ्के वैदेही वा तपस्विनी। इमास्ता मन्मथवतां हिताः प्रतिहता दिशः अनुलिप्ता इव घनैः नष्टग्रहनिशाकराः। क्वचिद्बाष्पाभिसमृद्धान् वर्षागमसमुत्सुकान् कुटजान् पश्य सौमित्रे पुष्पितान् गिरिसानुषु। मम शोकाभिभूतस्य कामसन्दीपनान् स्थितान् रजःप्रशान्तं सहिमोद्यवायुः निधागदोषप्रसराः प्रशान्ताः। स्थिता हि यात्रा वसुधादिपानां प्रवासिनो यान्ति नराः स्वदेशान्। सम्प्रस्थिता मानस वासुलुब्धाः प्रियान्विताः सम्प्रति चक्रवाकाः। अभीष्णवर्षोदक वीक्षतेषु यानानि मार्गेषु न सम्पतन्ति। क्वचित् प्रकाशं क्वचिदप्रकाशं नभःप्रकीर्णाम्बुधर विभाति। क्वचित् क्वचित् पर्वतसन्निरुद्धं रूपं यथा शान्तमहार्णवस्य। व्याविष्टितं सर्जकदम्बपुष्पैः नवं जलं पर्वतधातुताम्रं मयूरकेकाभिरनुप्रयातं शैलापगाः शीघ्रतरं वहन्ति। रसाकुलं षट्पदसन्निकाशं प्रभुज्यते जम्बुफलं प्रकापम् अनेकवर्णं पवनावधूतं भूमौ पतत्याम्रफलं विपक्वम्। विद्युत्पताकाः सबलाकमालाः शैलेन्द्रकूटाकृतिसन्निकाशाः गर्जन्ति मेघाः समुदीर्णनादा मत्ता गजेन्द्रा इव संयुगस्ताः। वर्षोदकाप्यायितशाद्वलानि प्रवृत्तनित्योत्सवबर्हिणानि
वनानि निर्वृष्टबलाहकानि पश्यापराह्नेष्वधिकं विभान्ते समुद्वहन्तः सलिलातिभारं बलाकिनो वारिधरानदन्तः महत्सु शृङ्गेषु महीधराणां विष्ट्रम्य विष्ट्रम्य पुनः प्रयान्ते मेघाविकामा परिसम्पतन्ते सम्मोदिता भाति बलाकपङ्क्तिः वातावधूता वरपौण्डरीके लम्बेव माला रचिताम्बरस्यां बालेन्द्रगोपान्तरचित्रितेन विभाति भूमिर्नवशाद्वलेन गात्रानुवृत्तेन शुकप्रभेण नारीबलाक्षोक्षितकम्बलेन निद्राशनैः केशवमभ्युपैते द्रुतं नदे सागरमभ्युपैते हृष्टाबलाका घनमभ्युपैते कान्तासकामा प्रियमभ्युपैते जातापनान्ताः शिखिसम्प्रनृत्ताः जाता कदम्बाः सकदम्बशाखाः जाता वृषा गोषु समानकामां जाता मही सस्यवनाभिरामां वहन्ति वर्षन्ति नदन्ति बान्ते ध्यायन्ति नृत्यन्ति समाश्वसन्ते नद्यो घना मत्तगजामनान्ताः प्रिया विहीनाः शिखिनः प्लवङ्गमाः प्रहर्षिताः केतकपुष्पगन्धम् आघ्राय खिष्टा वननिर्झरेषु प्रपातशब्दा कुलिता गजेन्द्राः सार्धं मयूरैः समुदानदन्ते धारानिपातैरभिहन्यमानाः कदम्बशाखासु विलम्बमानाः क्षणार्जितं पुष्परसावगाढं शनैर्मदं षट्चरणात्यजन्ते अङ्गारचूर्णोत्करसन्निकाशैः फलैः सुपर्याप्तरसैः समृद्धैः जम्बूद्रुमाणां प्रविभान्ति शाखा निलीयमाना इव षट्पदोगैः तडित्पताकाभिरलङ्कृतानाम् उदीर्णगम्भीरमहार्वाणां विभान्ति रूपाणि बलाहकानां रणोद्यतानामिव वारणानां मार्गानुगः शैलवनानुसारे सम्प्रस्थितो मेघरवं निशम्य युद्धाभिकामः प्रतिनागशङ्की मत्तो गजेन्द्रः प्रतिसन्निवृत्तः क्वचित् प्रगीता इव षट्पदौगैः क्वचित् प्रनृत्ता इव नीलकण्ठैः क्वचित् प्रमत्ता इव वारणेन्द्रैः बिभान्त्यनेकाष्ट्रयिणो वनान्तोऽहम् कदम्बसर्जार्जुनः कन्दलाढ्या वनान्तभूमिर्नववारिपूर्णां मयूरमत्ताभिरुतप्रणृतैः आपानभूमिप्रतिमा विभाति मुक्ता सकाशं सलिलं पतद्वै सुनिर्बलं पत्रपुटेषु गग्धं हृष्टा विवर्णच्छदना विहङ्गाः सुरेन्द्रदत्तं त्रिषिताः प्रभन्ति षट्पादतन्त्रे मधुराभिधानं प्लवङ्गमोदीर्यितकण्ठतालम् आविष्कृतं मेघमृदङ्गनादै वनेषु सङ्गीतमिव प्रवृत्तम् क्वचित् प्रणृत्तैः क्वचिदुन्नदद्भिः क्वचिच्च वृक्षाग्रनिषण्णकायैः व्यालम्बबर्काभरणैर्मयूरैः वनेषु सङ्गीतमिव प्रवृत्तम् स्वनैर्गणानां प्लवगाः प्रबुद्धां विहाय निद्रां चिरसन्निरुद्धाम् अनेकरूपाकृतिवर्णनादां नवाम्भुधाराभिहता नदन्ति नद्यत्समुद्वाहितचक्रवाका तटानि शीर्णान्यपवाहयित्वा दृप्तादवप्रावृतपूर्णभोगां धृतं स्वभर्तारमुपोपयान्ति नीलेषु नीलाः प्रविभान्ति सक्तां मेघेषु मेघा नववारिपूर्णाः दवाग्निदग्धेषु दवाग्निदग्धाः शैलेषु शैला इव बद्धमूलाः
प्रहृष्टसन्नादितबर्हिणानि सशक्रगोपाकुलशाद्वलानि चरन्ति नीपार्जुनवासितानि गजासुरम्याणि वनान्तराणि नवाम्बुदाराहतकेसराणि द्रुतं परित्यज्य सरोरुहाणि कबन्धपुष्पाणि सकेसराणि वनानि हृष्टा भ्रमराः पतन्ति मत्ता गजेन्द्रा मुदिता गवेन्द्रा वनेषु विश्रान्ततरा मृगेन्द्राः रम्या नगेन्द्रा निभृता नरेन्द्राः प्रक्रीडितो वारिधरैः सुरेन्द्रः मेघासमुद्दोतसमुद्रनादां महाजलोगैर्गगनावलम्बाः नदीस्तटाकानि सरांसि वापि महीचकृत्स्नामपवाहयन्ति वर्षप्रवेगा विपुलाः पतन्ति प्रभान्ति वाताः समुदीर्णघोषाः प्रनष्टकूलाः प्रवहन्ति शीघ्रं नद्यो जलैर्विप्रतिपन्नमार्गाः नरैर्नरेन्द्रायव पर्वतेन्द्राः सुरेन्द्रदत्तैः पवनोपनीतैः गणाम्बुकुम्भैः अभिषिच्यमाना रूपं श्रियं स्वामिव दर्शयन्ति गणोपगूढं गगनं ततारं स भास्करो दर्शनमभ्युपैति नभैर्जलोघैर्धरणी वितृप्ता तमो विलिप्ता न दिशप्रकाशाः महान्तिकूटानि महीधराणां धाराभिद्वौतान्यधिकं विभान्ति महाप्रमाणैर्विपुलैः प्रपातैः मुक्ताकलापैरिव लम्बमानैः शैलोपलप्रस्खलमानवेगाः शैलोत्तमानां विपुलाः प्रपाताः गुहासु सन्नादितबर्हिणासु हाराविशीर्यन्त इवाभिभान्ति शीघ्रप्रवेगा विपुलाः प्रपाता निर्धौतशृङ्गोपतला गिरीणां मुक्ताकलापा प्रतिमाः पतन्तो महागुहोतङ्गतले द्रियन्ते सुरता मर्धविच्छिन्नाः स्वर्गस्त्रीहारमौक्तिकाः पतन्ती वाकुलादिक्षु तोयधाराः समन्ततः निलीयमानैः विहगैः निमीलद्भिश्च पङ्कजैः विकसन्त्या च मालत्यां गतोत्तं ज्ञायतेरभिः वृत्ता यात्रा नरेन्द्राणां सेनापथ्येव वर्तते वैराणि चैव मार्गाश्च सलिलेन समीकृताः मासी प्रोष्ठपदे ब्रह्म ब्राह्मणानामधीयताम् अयमध्यायसमयः सामगानामुपस्थितः निवृत्तकर्मायतनो नूनं सञ्चितसञ्चयः आषाढेऽभ्युपगतो भरतः कोसलाधिपः नूनमापूर्यमाणायाः सरव्या वर्धतेरयः मां समीक्ष्य समायान्तम् अयोध्याया इव स्वनः इमाः स्फीतगुणावर्षाः सुग्रीवः सुखमश्नुते विजितारिः सदारश्च राज्ये महति च स्थितः अहं तु हृतदारश्च राज्याच्च महतच्युतः नदीकूलमिव क्लिन्नम् अवसीदामि लक्ष्मणाम् शोकश्च मम विस्तीर्णो वर्षाच्च वृषदुर्गमाः रावणश्च महान् शत्रु अपारं प्रतिभाति मे अयात्रां चैव दृष्ट्वेमां मार्गां च वृषदुर्गमान् प्रणते चैव सुग्रीवे न मया किञ्चिदीरितम् अपि चातिपरिक्लिष्टं चिराद्दारैः समागतम् आत्मकार्यागरीयत्वाद् वक्तुं नेच्छामि वानरम् स्वयमेव हि विक्रम्य ज्ञात्वा कालमुपागतम् उपकारं च सुग्रीवो
वेत्सते नात्र संशयः। तस्मात् कालप्रतीक्षोऽहं स्थितोऽस्मि शुभलक्षणां सुग्रीवस्य नदीनां च प्रसादमनुपालयन्। उपकार्येण वीरो ह्ये प्रतिकार्येण युज्यते अकृतज्ञो प्रतिकृतो हन्ति सत्त्ववतां मनः। तेनैव मुक्तः प्रणिधाय लक्ष्मणः कृताञ्जलिस्तत्प्रतिपूज्य भाषितम् उवाच रामं स्वभिरामदर्शनं प्रदर्शयन् दर्शनमात्मनः शुभम्। यथोक्तमेतत्तव सर्वमीप्सितं नरेन्द्रकर्ता न चिराद्धरीश्वरः शरप्रतीक्षः क्षमतामिमं भवान् जलप्रपातं रिपुनिग्रहे धृतः। यथोक्तमेतत्तव सर्वमीप्सितं नरेन्द्रकर्ता न चिराद्धरीश्वरः शरप्रतीक्षः क्षमतामिमं भवान् जलप्रपातं रिपुनिग्रहे धृतः। इति श्रीमद् रामायणे किष्किन्धाकाण्डे 28 सर्गः। श्रीसीतालक्ष्मणभरतशत्रुघ्न हनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।